श्रृण्वन्नोतिभिः ओम श्री महागणपतये नमः। मूषिकध्वजाय विद्महे गजवक्त्राय धीमहि गणेश प्रचोदयात्। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरे श्रीबोधसमस्तदेवनिधां लोकैकदीपाङ्कुरा श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्र गङ्गाधरा त्रयलोक्यकुटुम्बिनीं सरसिजा वन्दे मुकुन्दप्रिया महादेवी च विद्महे तन्नो लक्ष्मी प्रचोदयात्। यासा पद्मासनस्था विपुलकटितटे भद्रायदाक्षी गम्भीरावर्तनाभिः स्तनवर्णमिदा शुभ्रवस्त्रोत्तरीया लक्ष्मी दिव्ये गजेन्द्रै मणिगणकसितैः स्नामिदा हेमकुम्भैः नित्यं सा पद्महस्ता मम वसति गृहे सर्वमाङ्गल्ययुक्ता महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते चक्रगदागस्ते महालक्ष्मी नमोऽस्तुते आद्यन्तरगिते देवी आदिशक्ति महेश्वरी योगज्ञे योगशम्भूते महालक्ष्मी नमोऽस्तुते महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। महादेवी च विद्महे रुद्रपत्नी च धीमहि तन्नो गौरी प्रचोदयात्। पेर மட்டும் நான் அந்த பேரு நட்சத்திரம் துணி இம்மா கீழே விழுந்துருச்சு பாருங்க சுவாமி சுவாமி இங்க பாருங்க பரத சுவாமி अस्रक्यां सुबदितो ममोपात्त समस्त दुर्यक्षेत्वाय श्री पार्वती परमेश्वर प्रीत्यर्थम एमपी नरेश कुमार नामधेस्य ज्येष्ठा नक्षत्रे वृश्चिकराशुजातस्य मलर्विली नामधेस्य पुराड़ा नक्षत्रे धनुराशुजातस्य दिनेश कुमार नामधेस्य आयल्य नक्षत्रे कनकराशुजातस्य रानी अभिरामी नामधेस्य उत्तराड़ा नक्षत्रे मकरराशुजातस्य सेल्वकुमार नामधेस्य ज्येष्ठा नक्षत्रे वृश्चिकराशुजातस्य उमारानी नामधेस्य कृत्तिका नक्षत्रे ऋषभराशुजातस्य लक्षिताश्री नामधेस्य भरणी नक्षत्रे मेषराशुजातस्य सेल्वराज नामधेस्य उत्तरत्तादि नक्षत्रे मीनराशुजातस्य मुत्तलक्ष्मी नाम्याः उत्तरायण नक्षत्रे धनुराशुजातस्य मणिकण्ठन नामधेस्य भरणी नक्षत्रे मेषराशुजातस्य जयंत उत्तरम नामधेस्य मकरराजादित्य गुरुप्रिया नाम्याः सविता नक्षत्रे कुंभराशुजातस्य स्वर्णपुष्पलक्ष्मी नामधेस्य मूला नक्षत्रे धनुराशुजातस्य संतोष कुमार नामधेस्य अपभरणी नक्षत्रे मेषराशुजातस्य जवहर नामधेस्य आश्लेषा नक्षत्रे कनकराशुजातस्य प्रवीण बालाजी नामधेस्य पुराड़ नक्षत्रे धनुराशुजातस्य ऐश्वर्या नाम्याः पुष्य नक्षत्रे कनकराशुजातस्य रघुनंदन नामधेस्य उत्तरत्तादि नक्षत्रे मीनराशुजातस्य शक्तिवेल नामधेस्य उत्तरत्तादि नक्षत्रे मीनराशुजातस्य श्रीवत्सन नामधेस्य कुमार नामधेस्य श्रीवत्स गोत्रोद्भवस्याः अपवर नक्षत्रे मेषराशुजातस्य वादल गोत्रोद्भवस्याः उत्तराषाढ़ नक्षत्र धनुराशुजातस्य कविकौशिक नामधेयस्याः वादल गोत्रोद्भवस्याः उत्तरबल्ग नक्षत्रे सिंहराशुजातस्याः राजगोपाल नामधेयस्याः रेवती नक्षत्रे बीडराशुजातस्याः रेवती नाम्नीनां कृत्तिका नक्षत्रे मेषराशुजातस्याः कार्तिक नामधेयस्याः अश्विनी नक्षत्रे मेषराशुजातस्याः समत् नामधेयस्याः उत्तराषाढ़ नक्षत्रे धनुराशुजातस्याः कौशिक नामधेयस्याः श्रेष्ठा नक्षत्रे कुंभराशुजातस्याः मान्वी नाम्नीनां मृगशीरो नक्षत्रे मिथुनराशुजातस्याः तन्वी नाम्नीनां तिरुनावकरस रामस्वामी नामधेयस्याः विशाखा नक्षत्र तुलाराशुजातस्याः परान्कुश महर्षि गोत्रोद्भवस्याः रेवती नक्षत्रे बीडराशुजातस्याः संजीवी नाम्नीनां हस्ता नक्षत्र कन्याराशुजातस्याः दीपा नाम्नीनां मृगशीर्षा नक्षत्रस्यां तरा नाम्नीनां अश्विनी नक्षत्र मेषराशुजातस्याः वेंकटेश नामधेयस्याः
आरुद्रा नक्षत्रे मिथुनराशौ जातस्याः कल्पना नाम्नीनां नारायणं नामधेयस्याः उत्तरप्रोष्ठवद नक्षत्रे मीनराशौ जातस्याः भवनन्दिनी नाम्नीनां मूला नक्षत्रे धनुराशौ जातस्याः सिन्धुजा नाम्नीनाम् आश्लेषा नक्षत्रे कनकराशौ जातस्याः उत्तराषाढ नक्षत्रे धनुराशौ जातस्याः जीवानन्द नामधेयस्याः उत्तकुमरन् नामधेयस्याः मघा नक्षत्रे सिंहराशौ जातस्याः कनकेश्वरी नाम्नीनाम् आरुद्धा नक्षत्रे मिथुनराशौ जातस्याः रुद्रेश्वर नामधेयस्याः स्वाति नक्षत्रे तुलाराशौ जातस्याः परिमला नाम्नीनाम् उत्तरबलग नक्षत्रे कन्याराशौ जातस्याः सतीश नामधेयस्याः उत्तरप्रोष्ठपद नक्षत्रे मीनराशौ जातस्याः मैथिली नाम्नीनाम् आस्तेजा नक्षत्रे कनकराशौ जातस्याः सुब्रह्मण्य नामधेयस्याः श्रवण नक्षत्रे मकरराशौ जातस्याः कार्तिका नाम्नीनां श्रविष्ठा नक्षत्रे कुम्भराशौ जातस्याः नेत्रूप काश्यप ऋषिगोत्रोद्भवस्याः उत्तराषाढ नक्षत्रे मकरराशौ जातस्याः कृष्णमूर्ति नामधेयस्याः उत्तरप्रोष्ठपद नक्षत्रे मीनराशौ जातस्याः रुक्मिणी नाम्नीनां श्रीवत्सगोत्रोद्भवस्याः पूर्वप्रोष्ठपद नक्षत्रे कुम्भराशौ जातस्याः राजा रामन् नामधेयस्याः पुष्यनक्षत्रे कनकराशौ जातस्याः हेमा नाम्नीनां पूर्वाषाढ नक्षत्रे धनुर्राशौ जातस्याः हासना नाम्नीनां पूर्वप्रोष्ठपद नक्षत्रे कुम्भराशौ जातस्याः रामस्तेयन् नामधेयस्याः भारद्वाजगोत्रोद्भवस्याः उत्तरप्रोष्ठपद नक्षत्रे मीनराशौ जातस्याः पिच्चुमणि नामधेयस्याः पूर्वप्रोष्ठपद नक्षत्रे मीनराशौ जातस्याः कामाक्षी नाम्नीनां मघा नक्षत्रे सिंहराशौ जातस्याः कुमार नामधेयस्याः तदभिषक् नक्षत्रे कुम्भराशौ जातस्याः रेवती नाम्नीनां वेंकटेश विश्वनाथ नामधेयस्याः मूला नक्षत्रे धनुर्राशौ जातस्याः राजा मुत्तुरामन् नामधेयस्याः उत्तराषाढ नक्षत्रे धनुर्राशौ जातस्याः जयश्री नाम्नीनां विल्लियन् गिरिगोत्रोद्भवस्याः उत्तराषाढ नक्षत्रे मकरराशौ जातस्याः संतोष कुमार नामधेयस्याः रेवती नक्षत्रे मीनराशौ जातस्याः दारिनाथ नामधेयस्याः गोत्रोद्भवस्याः उत्तकायल्य गोत्रोद्भवस्याः तुला नक्षत्र विशाख नक्षत्र तुलाराशौ जातस्याः निरञ्जना नाम्नीनां दीपक प्रसन्ना नामधेयस्याः प्रकाश नामधेयस्याः मूला नक्षत्र धनुराशौ जातस्याः शरण्या नाम्नीनां प्रविष्टा नक्षत्र कुम्भराशौ जातस्याः जय आकाश नामधेयस्याः उत्तराषाढ नक्षत्र मकरराशौ जातस्याः तरुण कुमार नामधेयस्याः स्वाति नक्षत्र तुलाराशौ जातस्याः कडकल पूर्वाषाढ नक्षत्रे धनुर्राशौ जातस्याः बालचंद्र नामधेयस्याः प्रविष्टा नक्षत्रे कुम्भराशौ जातस्याः वीरमहालक्ष्मी नाम्नीनां अनुराधा नक्षत्रे वृश्चिकराशौ जातस्याः प्रमोद नामधेयस्याः रामचंद्र नामधेयस्याः श्रृंगदी गोत्रोद्भवस्याः पुष्य नक्षत्रे कनकराशौ जातस्याः निशांत नामधेयस्याः मघा नक्षत्रे सिंहराशौ जातस्याः सुस्मिता नाम्नीनां सदय नक्षत्र कुम्भराशौ जातस्याः वसिष्ठ गोत्रोद्भवस्याः सरवणन् नागराज नामधेयस्याः रोगिणी नक्षत्र ऋषभराशौ जातस्याः मीरा राघवेन्द्रन् नामधेयस्याः मूला नक्षत्र धनुराशौ जातस्याः अनिरुद्ध सरवणन् नामधेयस्याः स्वाति नक्षत्र तुलाराशौ जातस्याः स्वाति नक्षत्र तुलाराशौ जातस्याः अविनाश श्रवण अभिषा सरवणन् नामधेयस्याः मृगशीर्ष नक्षत्रे मिथुनराशौ जातस्याः मृगशीरो नक्षत्रे ऋषभराशौ जातस्याः वेंकटेश बाबू नामधेयस्याः ज्येष्ठा नक्षत्रे वृश्चिकराशौ जातस्याः ललिता नाम्नीना भवर नक्षत्रे मेषराशौ जातस्याः साई रोशन नामधेयस्याः रेवती नक्षत्रे मीनराशौ जातस्याः स्नेहा नाम्ना उत्तरप्रोष्ठपद नक्षत्रयुक्तायां बालाजी नामधेयस्याः स्वाति नक्षत्रे तुलाराशौ जातस्याः लक्ष्मी नाम्नीनां पुनर्वसु नक्षत्रयुक्तायां कृत्तिका कृष्ण नामधेयस्याः पुनर्वसु नक्षत्रयुक्तायां श्री अभिरामी नाम्नां पूर्वप्रोष्ठपद नक्षत्रयुक्तायां सुगवनं नामधेयस्याः अश्विनी नक्षत्रयुक्तायां कल्पना नामधेयस्याः श्रवण नक्षत्रे मकरराशौ जातस्याः वेलु नामधेयस्याः स्वाति नक्षत्रे तुलाराशौ जातस्याः लावण्या नाम्नीनाम् अश्विनी नक्षत्रे मेषराशौ जातस्याः मिथुनराशौ जातस्याः वेंकटेश नामधेयस्याः मघा नक्षत्रयुक्तायां सिंहराशौ जातस्याः राजशेखर नामधेयस्याः चित्रा नक्षत्रे तुला कन्या राशौ जातस्याः ऐश्वर्या नाम्नीनां
पुनर्वसु नक्षत्रे मिथुनराशौ जातस्याः वल्लभरक्षित नामधेयस्याः शतभिषक नक्षत्र कुंभराशौ जातस्याः वल्लभकार्तिक नामधेयस्याः शतभिषक नक्षत्र कुंभराशौ जातस्याः निशा नाम्नीनाम् अनुराधा नक्षत्रे वृश्चिकराशौ जातस्याः शक्तिवेल नामधेयस्याः उत्तरफल्गुन नक्षत्रे कन्याराशौ जातस्याः कार्त्यायनी नाम्नीनाम् उत्तरप्रोष्ठपदा नक्षत्रे मीनराशौ जातस्याः लक्षणा नाम्नीनाम् अभवर नक्षत्रे मेषराशौ जातस्याः साई संतोष नामधेयस्याः रेवती नक्षत्रे मीनराशौ जातस्याः तनिषा नाम्नीनाम् स्वाति नक्षत्रे तुलाराशौ जातस्याः गोत्रोद्भवस्याः श्रीवत्स गोत्रोद्भवस्याः बालाजी नामधेयस्याः ज्येष्ठा नक्षत्रे वृश्चिकराशौ जातस्याः रम्या बालाजी नाम्नीनाम् उत्तराषाढ़ नक्षत्रे मकरराशौ जातस्याः अनिरुद्ध श्रीनिवास नामधेयस्याः मगा नक्षत्र सिंहराशौ जातस्याः संजना बालाजी नामधेयस्याः भरणी अभबर नक्षत्रे मेषराशौ जातस्याः नटराजन रामस्वामी नामधेयस्याः पुनर्वसु नक्षत्रे मिथुनराशौ जातस्याः कमलवेणी नाम्नीनाम् नटराजन नामधेयस्याः आरुद्रा नक्षत्रे मिथुनराशौ जातस्याः महेन्द्रन नामधेयस्याः मगा नक्षत्र सिंहराशौ जातस्याः प्रियदर्शिनी नाम्नीनाम् हस्ता नक्षत्र कन्याराशौ जातस्याः गायत्री नाम्नीनाम् मृगशीरो नक्षत्रे मिथुनराशौ जातस्याः संजित नामधेयस्याः उत्तरप्रोष्ठपदा नक्षत्रे मीनराशौ जातस्याः मोहन राज नामधेयस्याः पूर्वफल्गुन नक्षत्रे सिंहराशौ जातस्याः मुरली नामधेयस्याः मगा नक्षत्रे सिंहराशौ जातस्याः आनंदी नाम्नीनाम् कृत्तिका नक्षत्रे ऋषभराशौ जातस्याः सिद्धार्थ नामधेयस्याः श्रवण नक्षत्रे मकरराशौ जातस्याः विष्णुगोत्रोद्भवस्याः चित्रा नक्षत्रे तुलाराशौ जातस्याः शिवकुमार नामधेयस्याः रोहिणी नक्षत्रे ऋषभराशौ जातस्याः वर्षिणी नाम्नीनाम् मगा नक्षत्र सिंहराशौ जातस्याः अक्षय प्रसाद नामधेयस्याः मगा नक्षत्र सिंहराशौ जातस्याः मगा नक्षत्र सिंहराशौ जातस्याः कुमार नामधेयस्याः रेवती नक्षत्र शतभिषक नक्षत्र कुंभराशौ जातस्याः रेवती नाम्नीनाम् भारद्वाज गोत्रोद्भवस्याः विघ्नेश नामधेयस्याः पुनर्वसु नक्षत्रे कर्कटराशौ जातस्याः प्रदीपा नाम्नीनाम् उत्तरफल्गुन नक्षत्रे कन्याराशौ जातस्याः विनोद नामधेयस्याः उत्तरप्रोष्ठपदा नक्षत्रे मीनराशौ जातस्याः विमल नामधेयस्याः कृत्तिका नक्षत्रे ऋषभराशौ जातस्याः शैलजा नाम्नीनाम् उत्तरफल्गुन नक्षत्रे कन्याराशौ जातस्याः उत्तराषाढ़ नक्षत्रे बालाजी नामधेयस्याः कमली नाम्नां श्रविष्ठा नक्षत्रयुक्तायां महिलन नामधेयस्याः महानक्षत्रयुक्तायां सौंदरवल्ली नाम्नां चित्रा नक्षत्रयुक्तायां रोहत नामधेयस्याः अभवर नक्षत्रे मेषराशौ जातस्याः हरित गोत्रोद्भवस्याः विनायक रामस्वामी नामधेयस्याः रेवती नक्षत्रे मीनराशौ जातस्याः राजलक्ष्मी नाम्नीनां विशाल नक्षत्रे तुलाराशौ जातस्याः अरुणाचलम नामधेयस्याः रेवती नक्षत्रे मीनराशौ जातस्याः नटराजन नामधेयस्याः आश्लेषा नक्षत्रे कर्कटराशौ जातस्याः कामाक्षी नाम्नां हस्ता नक्षत्रे कन्याराशौ जातस्याः भारद्वाज गोत्रोद्भवस्याः विश्वनाथन नामधेयस्याः विशाल नक्षत्रे विशाखा नक्षत्र तुलाराशौ जातस्याः गोमती नाम्नाम् उत्तरप्रोष्ठपदा नक्षत्रे मीनराशौ जातस्याः रविराज सिंहम नामधेयस्याः स्वाति नक्षत्र तुलाराशौ जातस्याः निमली नाम्नीनाम् उत्तरफल्गुन नक्षत्रयुक्तायां राघव नामधेयस्याः पूर्वप्रोष्ठपदा नक्षत्रयुक्तायां अस्पृहा नाम्नीनाम् शतभिषक नक्षत्र कुंभराशौ जातस्याः गुणभाग्यलक्ष्मी नाम्नीनाम् श्रवण नक्षत्र मकरराशौ जातस्याः सुरेश नामधेयस्याः अश्विनी नक्षत्रयुक्तायां सुरेश नामधेयस्याः अश्वती नाम्नीनाम् शतभिषक नक्षत्रे कुंभराशौ जातस्याः रेवती नक्षत्रे मीनराशौ जातस्याः संध्या नाम्नीनाम् विष्णु नामधेयस्याः रोहिणी नक्षत्रे ऋषभराशौ जातस्याः सरवण नामधेयस्याः उत्तराषाढ़ नक्षत्रे धनुर्राशौ जातस्याः रानी योगेश्वरी नाम्नीनाम् मूला नक्षत्रे धनुर्राशौ जातस्याः इतिश नामधेयस्याः अभवर नक्षत्रे मेषराशौ जातस्याः आवयोः सकुटुम्बानां क्षेमस्थैर्य धैर्य वीर्य आयुरारोग्य अष्ट ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थ काम्य मोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थं इष्टकाम्यार्थसिद्ध्यर्थं समस्त दुरितोपशान्त्यर्थं सकलपीठा परिहारार्थं सकलरोगनिवृत्त्यर्थं
श्री महालक्ष्मी नित्य निवास सिद्ध्यर्थम श्री महालक्ष्मी अष्टोत्तर नामागम मध्य करिष्ये। ओम लक्ष्मीं क्षीरसमुद्रराज जनयां श्रियंगदामेश्वरी दासे भूत समस्त देव वनितां लोकैकदीपांकुरा श्रीमन्मन्दकटाक्षरत्व भव ब्रह्मेन्द्र गंगाधरा वाम त्रिजलोक्य कुटुम्बिनीं सरोजा वन्दे मुकुन्द प्रिया यासा पद्मा सरस्ता विबल करदटे भक्तभत्रा यदाक्षे गंभीरा वर्तनाभिः स्तनवरदपिता सुप्रवस्त्रोत्रिया लक्ष्मीर्दिव्ये गजेन्द्रे मणिकनकजिते स्थापिता हेमकुम्भे नित्यं सा पद्महस्ता मम सरगृह सर्वमाङ्गल्ययुक्ता महादेव्ये च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओम प्रकृत्यै नमः ओम विकृत्यै नमः ओम विद्यायै नमः ओम सर्वभूतकृतप्रदाय नमः ओम श्रद्धाय नमः ओम विभूत्यै नमः ओम सुरभ्यै नमः ओम परमात्मिकायै नमः ओम वाचे नमः ओम पद्मालयाय नमः ओम पद्माय नमः ओम सुजगे नमः ओम स्वाहायै नमः ओम स्वदाय नमः ओम सुदाय नमः ओम धन्याय नमः ओम गण्मये नमः ओम लक्ष्मीये नमः ओम नित्यपुष्टाय नमः ओम विभावर्ये नमः ओम अधिदगे नमः ओम नित्ये नमः ओम दीप्ताय नमः ओम वसुदाय नमः ओम वसुधारिण्ये नमः ओम अमलाय नमः ओम कान्ताय नमः ओम कामाक्षी नमः ओम क्षीरोदर संभवाय नमः ओम अनुग्रह प्रदाय नमः ओम उत्ताय नमः ओम अनुगाय नमः ओम हरिवल्लभाय नमः ओम अशोकाय नमः ओम अमृताय नमः ओम दीप्ताय नमः ओम लोकशोक विनाशिन्ये नमः ओम धर्मनिलयाय नमः ओम करुणाय नमः ओम लोकमित्र लोकमात्रे नमः ओम पद्मप्रियाय नमः ओम पद्महस्ताय नमः ओम पद्माक्षे नमः ओम पद्मसुन्दर्ये नमः ओम पद्मोद्भवाय नमः ओम पद्ममुख्ये नमः ओम पद्मनाभप्रियाय नमः ओम रमाय नमः ओम रमायै नमः ओम पद्ममालाधराय नमः ओम देव्ये नमः ओम पद्मिन्ये नमः ओम पद्मदन्दिन्ये नमः ओम पुण्यकान्ताय नमः ओम सुप्रसन्नाय नमः ओम प्रसादाभिषेकाय नमः ओम प्रभाहर्ये नमः ओम चन्द्रवदनाय नमः ओम चन्द्राय नमः ओम चन्द्रसहोदर्ये नमः ओम चतुर्भुजाय नमः ओम चन्द्ररूपाय नमः ओम इंद्राय नमः ओम इंदुशीतलाय नमः ओम अक्लोदजनन्ये नमः ओम पुष्ये नमः ओम शिवाय नमः ओम शिवंकर्ये नमः ओम सत्ये नमः ओम विमलाय नमः ओम विश्वजनन्ये नमः ओम तुष्ट्ये नमः ओम दारिद्र्यनाशिन्ये नमः ओम प्रीति पुष्करिण्ये नमः ओम शांताय नमः ओम शुक्लमालांबरधराय नमः ओम भास्कर्ये नमः ओम बिल्वनिलयाय नमः ओम परारोहाय नमः ओम यशस्विन्ये नमः ओम वसुन्धराय नमः ओम उदागाय नमः ओम हिरण्मये नमः ओम हेममालिन्ये नमः ओम धनधान्यगार्गे नमः ओम सिद्ध्ये नमः ओम सदा सौम्याय नमः ओम शुभप्रदाय नमः ओम नृपसेकदाय नमः ओम वन्दाय नमः ओम वसुप्रदाय नमः ओम शुभाय नमः ओम हिरण्यप्रियंकरे नमः ओम सुमन्तरदाय नमः ओम जयाय नमः ओम मंगलाय नमः ओम विष्णुभक्षस्थलस्थिताय नमः ओम विष्णुपत्ये नमः ओम प्रसन्नाक्षे नमः ओम नारायण समार्चिताय नमः ओम दारिद्र्यध्वंसिन्ये नमः ओम सर्वोपत्परवासिन्ये नमः ओम नवदुर्गाय नमः ओम महाकाल्ये नमः ओम ब्रह्म विष्णु शिवात्मिकाय नमः त्रिकालज्ञान संपन्नाय नमः ओम भुवनेश्वर्ये नमः ओम धनलक्ष्मी नमः ओम धान्यलक्ष्मी नमः ओम संधानलक्ष्मी नमः ओम विजयलक्ष्मी नमः ओम वीर्यलक्ष्मी नमः ओम अन्नलक्ष्मी नमः ओम ऐश्वर्यलक्ष्मी नमः ओम महालक्ष्मी नमः ओम नानाविध परिमलपत्र पुष्पाजलिं समर्पयामि। पितृदोष निवारण सिद्धिरस्तु महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। पितृदोष निवारण सिद्ध्यर्थं श्री महालक्ष्मी आशीर्वादे अनुकूल्यता सिद्ध्यर्थं सर्वमंगल मांगल्ये शिवे सर्वार्थ साधके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते सर्वस्यार्ति हरे देवी नारायणि नमोस्तुते नमस्तस्के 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 नमो नमः नमस्तस्के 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता
नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मेधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जयन्ती मङ्गलाकाले भद्रकाले कपालिने त्रिवादिवादात्री स्वाहा सुधा नमोऽस्ते मधुकै नम विधातृवरदे नमः रूपं देहि जयं देहि यशो देहि त्विषो देहि महालक्ष्मी आशीर्वाद बल सिद्धिरस्तु सकल पितृदोष निवारण सिद्धिरस्तु सर्वमंगल मांगल्ये शिवे सर्वार्थ साधके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते शरणागत दीनार्थ परित्राण परायणे ख्यातिहरे देवी नारायणि नमोस्तुते सदा संपूजिता पुष्पे गन्धरोपादिभिस्तदा दादिवित्तं पुत्रांश्च वतिं धर्मे गतिं शुभां श्रुतं हरति पापानि तथारोग्यं प्रयच्छति जीवेत् वर्षदं शाक्रम् अपमृत्युविवर्जितः ஆளுக்கு ஒரு பழமா எல்லாரும் கொடுக்கணும் இதோ தம்பி இங்கொண்டு முட்டாத மாடை பார்த்து எது அண்ணுக்குட்டியை மறந்துக்கே பா பா முட்டாதுதானே புதுசா இருக்கிறதுனால மிரளுதோ கோவிந்தாபாளையமா கோவிந்தபுரத்துல எல்லாம் இந்த மாதிரி கிடையாது எல்லாமே நாட்டு மாடு குஜராத் அப்ப அறுப்பு நாட்டு மாடலாம் இவன் முட்டை விடுறது இது நல்ல பிரமாதமா அது நல்ல பிளான் சம்பத் இருந்தாங்க கொடுத்துட்டு சாப்பிடணும் ஆவல் இருக்கு சொன்னதை சாப்பிட்டேன்